नमस्कार मित्राणि शुभसन्ध्या। काण्ट्राक्ट् हैस्कूल् टीचर् विंशतिवर्षस्य ये विद्यार्थिनः सन्ति तेषां कृते सत्रमिदं वर्तते। सत्रेऽस्मिन् वयं चर्चां कुर्मः संस्कृतशिक्षणस्य उद्देश्यसम्पर्के। बहु गुरुत्वपूर्णभागः अस्ति एव। एतस्मात् सन्दर्भात् पूर्वमपि अङ्कद्वयम् अथवा अङ्कत्रयं तु सर्वदा आगच्छन् आसीत्, तथैव अधुनापि तथैव भविष्यति। अतः अत्यन्तं महत्त्वपूर्णभागः वर्तते एव। संस्कृतशिक्षणस्य किम् उद्देश्यम् अस्ति, महत्त्वं तु विषये तु चर्चां कृतवन्तः, किन्तु शिक्षणस्य किम् उद्देश्यम् अस्ति एतस्मिन् सन्दर्भे चर्चां कुर्मः एव। पूर्वं वयं संस्कृतभाषाविज्ञानविषये, भाषामनोविज्ञानविषये पूर्वमेव चर्चां कृतवन्तः। पुनश्च संस्कृतशिक्षादानपद्धतिसम्पर्के माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वं, पुनश्च संस्कृतशिक्षणस्य सामान्यमहत्त्वविषये अपि चर्चा जाता एव। यदि भवन्तः एतत् सर्वं न दृष्टवन्तः, ऐ बटन् मध्ये लिङ्क् अस्ति, तत्र गत्वा भवन्तः द्रष्टुम् अर्हन्ति, अथवा प्लेलिस्ट् मध्ये अपि गत्वा भवन्तः द्रष्टुम् अर्हन्ति एव। एका सामान्यसूचना अस्ति, भारते यदि वयं पश्यामः तर्हि 82 अधिक 700 भाषाः उपलब्धाः सन्ति एव। नाम 82 भाषाः सन्ति। यथा उत्कलप्रदेशे यदि भवन्तः पश्यन्ति, उत्कलप्रदेशे एव प्रायः 10 अथवा 15 भाषाः सन्ति। यथा उडियाभाषा मुख्यभाषा भवति, सम्बलपुरी भाषा भवति, सम्बल पश्चिम उत्कले प्रचलति, कुई भाषा प्रचलति आदिवासीप्रदेशेषु। अतः तथैव अतः संशयः एव नास्ति यत् नाम प्रायः 82 अधिक 700 भाषाः भारते सन्ति इति। तेषु बहूनां भाषाणाम् अपि व्याकरणं नास्ति, केवलं कथितभाषारूपेण ताः भाषाः सन्ति। किन्तु तासु भाषासु 63 नाम संख्यकाः भाषाः, 63 भाषाः एव अणभारतीयभाषाः, इत्युक्ते भारतीयभाषाः न। यथा इदानीं भवन्तः पश्यन्तु, आङ्ग्लभाषा भारतीयभाषा नास्ति, चैनीस् भाषा भवतु, जर्मनी भाषा भवतु, एवं प्रकारेण बह्व्यः भाषाः सन्ति। आङ्ग्लभाषा एव विविधरूपेण विभक्ता अस्ति एव। अमेरिकन् इङ्ग्लिश् भिन्नम् अस्ति, लण्डन् इङ्ग्लिश् भिन्नम् अस्ति। अतः एवं प्रकारेण एव 63 भाषाः अणभारतीयभाषाः सन्ति। किन्तु अस्माकं व्यवहारदृष्ट्या एव 15 भाषाः सन्ति, यः भाषा अस्माकं जीवन उपयोगः भवति, लिखितभाषारूपेण अपि उल्लिखिता अस्ति। भाषासम्पर्के अस्ति, पूर्वमपि उक्तवान्, पुनश्च एकवारं स्पष्टं करोमि। भाषासम्पर्के अस्माकं 343 आर्टिकल् 343 मध्ये एव राष्ट्रभाषा हिन्दी, तत्र क्षम्यतां राजभाषा हिन्दी, तत्र अस्माकं लिपि पुनश्च देवनागरी इति उल्लिखिता अस्ति। संविधानस्य 8 अनुच्छेदे 22 भाषाणां विषये अपि उल्लिखितः अस्ति। कदाचित् एतस्मात् अपि प्रश्नाः भवन्ति, अतः सामान्यरूपेण अत्र भवतां पुरस्तात् उपस्थापितवान्। इदानीं पश्यन्तु, शिक्षणस्य उद्देश्यं किम् अस्ति। अत्र उद्देश्यं द इत्यत्र विसर्गस्य लोपः, रेफ् इत्यस्य एकारस्य लोपः जातः एव, भ्रमवशात्। हाँ, शिक्षण उद्देश्यम्, अस्माकं शिक्षणस्य किम् उद्देश्यम् अस्ति। उद्देश्यद्वयं भवति। व्यवहारके कौशलप्राप्ति, अस्माकं व्यवहारे कुशलता प्राप्ति प्रथमम् उद्देश्यं। द्वितीयम् उद्देश्यं भवति प्रभाव उत्पादकता। शिक्षणे यथा प्रभावः अस्माकं भविष्यति, छात्राणां पुरतः अस्माकं प्रभावः यथा पतिष्यति, तद् अन्यम् एकम् अस्माकं शिक्षण उद्देश्यं भवति। पुनश्च चरित्रनिर्माणम्, अर्थात् व्यवहारे कौशलप्राप्ति, यथा तस्य व्यवहारः इदानीम् अस्ति तत्र सम्पूर्णरूपेण परिवर्तनं। यदि सः सम्यक् रूपेण व्यवहारं न करोति, तस्य व्यवहारः असमीचीनम् अस्ति, तस्य व्यवहारे नाम सुव्यवहारः परवर्तिसमये अस्ति प्रभाव उत्पादकता। यदि सः शिक्षां गृह्णाति, तर्हि शिक्षाग्रहणात् परं सः समाजे तस्य यथा प्रभावः भविष्यति, तदपि अस्माकं शिक्षणस्य अन्यम् एकम् उद्देश्यं भवति। उद्देश्यमिति शब्दं कथं निष्पन्नः भवति, एकवारं सामान्यरूपेण जानीमः। उद्देश्यं शब्दः अथवा संस्कृतशिक्षणस्य उद्देश्यम् उत् उपसर्गपूर्वकं दिस् धातु कर्मणि प्रत्यये उद्देश्यशब्दं निष्पन्नः भवति। इति उद्देश्यशब्दम् एकवारं वयं पश्यामः। उत् उपसर्गः अत्र अस्ति, पुनश्च दिस् धातुः अस्ति, अन्ते अस्ति ण्यत् प्रत्ययः। एतेषां योजनेनैव उद्देश्यशब्दं निष्पन्नः भवति। उद्देश्यशब्दस्य अर्थं किम् अस्ति। दिशानिर्देशनं कार्यकरणम् इति। अर्थात् दिशा अर्थात् दिगनिर्देशनं, कार्यं कर्तुमेव मार्गं दर्शयति, पुनश्च लक्ष्यं प्रति अपि प्रेरयति। दिशां दर्शयति, लक्ष्यं प्रति प्रेरयति। अर्थात् अत्र उदाहरणमेकं वदामि, मातृभाषया वदामि।
आमर लक्ष्य अच्छी जे गोटे शिक्षक हेबा ताहा होची लक्ष्य आमर, किंतु सही क्षेत्र में आमको किए देखा ना दिग निर्धारण करुच्ची ना प्रत्येक दिन आमको 2 घंटा परिश्रम करने को पड़ो संस्कृत निमंते अन्य विषय गुड़िक आमको 2 घंटा परिश्रम करने को पड़ो जहाद्वारा आम गोटे भल स्कोर कर एणु आमर लक्ष्य रही कौन ना गोटे भल संस्कृत शिक्षक हेबा। तो ये भल संस्कृत शिक्षक होगापी आमको किए मार्ग देखा ना सीएच रे भल नंबर करने आमको किए मार्ग देखा ना प्रत्येक दिन 2 घंटा जो परिश्रम करुँच सी हूँ आमर दिग। प्रत्येक दिन 2 घंटा जदि आम परिश्रम करवा एवं संस्कृत निमंते एवं अन्य विषय पे जो 2 घंटा लगे परिश्रम करवा ताहले आमे आम लक्ष्य स्थल में पहुँची पारिबा। सेहीपरि किछ जन मध्य कौन करते निज लक्ष्य स्थल में पहुँचापी विभिन्न जगह मध्य कोचिंग मध्य नौचंती। तो ये मध्य कौन रही ना लक्ष्य पाखे पहुँचापी कोचिंग कौन करुच्ची ना ये आपन को दिग निर्धारण सी कौन कर मॉक टेस्ट कर लक्ष्य स्थल में पहुँचापी से लक्ष्य स्थल में आपको निकट लक्ष्य स्थल में पहुँचापी कौन करुच्ची ना प्रैक्टिस बारंबार करुच्ची खराब रिजल्ट करता पिलामानंक किसी एक्स्ट्रा व्यवस्था करुच्ची अर्थात निज लक्ष्य पर्यंत पहुँचापी आपन को जी रास्ता देखा तो सी हूँ उद्देश्य। आपन उद्देश्य अर्थ कौन कही ना दिशा निर्देश करण अर्थात मार्ग देखा लक्ष्य पर्यंत पहुँचाइबापी। आपण लक्ष्य हूँ संस्कृत शिक्षक होगा तो संस्कृत शिक्षक होगापी जी आपको मार्ग देखा सठिक मार्ग देखा जो मार्ग में आप चाहते ताकू आम कहीपर उद्देश्य बोली। अग्रे पुनश्च पश्यामः शिक्षण उद्देश्यान् यदि एक बार वयं पश्यामः उद्देश्य विषय तो ज्ञातवन्तः एव। शिक्षण उद्देश्य विषय यदि वयं पश्यामः तत्र त्रयः मुख्य बिन्दवः सन्ति एव। एका अस्ति दिशा, द्वितीय अस्ति व्यवस्थित परिवर्तनम्, अन्ते अस्ति क्रिया। अतः उद्देश्यानां निर्धारणं विवेक माध्यमेन एव करणीयम्। अर्थात उद्देश्य यदि निर्धारणं कुर्मः तर्हि विवेक अर्थात स्वचिन्तन द्वारा एव करणीयम् अस्ति। संस्कृत शिक्षणस्य तथैव उद्देश्यानां निर्धारण समये अस्माकं त्रयः मुख्यः पक्षाः सन्ति। एकं भवति ज्ञानात्मकपक्षः यत्र ज्ञानस्य ग्रहणं भवति, भावात्मकपक्षः यत्र वयं चिन्तनं कृत्वा किमपि प्रकाशयामः, अन्ते अस्ति मनोगत्यात्मकपक्षः अथवा क्रियात्मकपक्षः। मनसु चिन्तनं कृत्वा यदि कार्येषु परिवर्तनं कुर्मः तदेव भवति मनोगत्यात्मकपक्षः अथवा प्रेरणात्मकपक्षः इति वक्तुमपि शक्नुमः एव। अत्र मुख्यत्र बिन्दूनां विषये सामान्य चर्चां कृत्वा अग्रे पश्यामः। दिशा इदानीं भवतः लक्ष्यं किम् अस्ति, उद्देश्यं किम् अस्ति, संस्कृतशिक्षकः एव। तदर्थं भवन्तः दिग्निर्धारणं कुर्वन्ति। किं नाम OSSTT परीक्षा उत्तीर्णा करणीया अस्ति, CST परीक्षा उत्तीर्णा करणीया अस्ति। तदर्थं भवन्तः परिश्रमं कुर्वन्ति दिवसे घण्टाचतुष्टयं। घण्टाचतुष्टयनिमित्तं दिग्निर्धारणं भवति। इदानीम् अवत् मम संस्कृतशिक्षकः भवितव्यम्, अतः दिवसे घण्टाचतुष्टयं मम पठनीयं। तत्र व्यवस्थितपरिवर्तनमपि आवश्यकम् अस्ति। व्यवस्थितपरिवर्तनम् इत्युक्ते भवतः आङ्ग्लभाषाक्षेत्रे यदि दुर्बलता अस्ति तदर्थं भवन्तः प्रयासं कुर्वन्ति। संस्कृत अवबोधन यदि भवतः कष्टं भवति भवन्तः वारं पुस्तकस्य पठनं कुर्वन्ति। अतः आवश्यकता अनुगुणं परिवर्तनानि यानि भवन्तः कुर्वन्ति तदेव भवति व्यवस्थितपरिवर्तनम् अर्थात् आवश्यकता अनुगुणं परिवर्तनम्। अन्ते अस्ति क्रिया। क्रिया इत्युक्ते यत् कार्यं चलति। वक्तुं पारयामः यत् संस्कृतशिक्षणस्य यदि उद्देश्यानां विषये चर्चां कुर्मः प्रारम्भिकसमये भवति दिशा दिगनिर्धारणं यत्र भवति, व्यवस्थितपरिवर्तनम् आवश्यकता अनुगुणं यत् परिवर्तनानि वयम् इच्छामः। अर्थात दिवसे वयं पूर्वं 10 वादने अस्माकं जागरणं भवति स्म, इदानीं 5 वादने जागरणं भवति। कोचिंग प्रति गच्छामः, पूर्वं कोचिंग व्यवस्था न आसीत्। अतः एवं एतत् सर्वं किम् अस्ति इत्युक्ते वक्तुं पारयामः आवश्यकता अनुगुणं परिवर्तनं चिन्तितवन्तः, अन्ते क्रियां कृतवन्तः। सामान्यरूपेण ओडिया भाषायां वदामि दिशा इत्युक्ते दिगनिर्धारणं भवति। दिशा माने दिगनिर्धारण आपण कले मते प्रत्येक दिन 4 घंटा पढ़िबार अछि। तो पूर्व आपणकर कौन व्यवस्था थिला ना आपण माने 8टा बेले उठुथिले, पुणी थे राति 2टा बेले 12टा घंटे समय सोउथिले, जहाँ किछि मध्ये करिकि। किंतु वर्तमान समय व्यवस्थित परिवर्तन कौन कले आपण एठी ना निजर लक्ष्य को साधन उद्देश्य को देखिले संस्कृत शिक्षक हबार अछि। एथिपై मध्ये दिन को 4 घंटा प्रयास करिवार अछि, से होचे मोर टार्गेट। एथि व्यवस्थित परिवर्तन कौन कले आपण 5टा बेले एठी उठिले, राति 11टा बेले आपण सोई पड़ले, सकाळ 5टा बेले उठिक आपण कौन कले पढ़ापढ़ी लागिगले। से अनुसार आप कौन कल जो टाइम टेबल कले ताकू व्यवस्थित परिवर्तन करेंगे एवं ताकू जदि आप पालन कले क्रियान्वय कले ताकू क्रिया बोली आम कहीपर। अर्थात प्रत्येक दिन आप 5टा बेले उठले 11टा बेले शोले दिन को 5-6 घंटा परिश्रम जदि कले ताले ताहा गला क्रिया। आ जदि आप सब जिन ठीक रूप में पालन कर उद्देश्य व लक्ष्य ऑटोमेटिकली पूरण होता है।
तो देखा संस्कृत शिक्षण से कौन 3टा उद्देश्य ये ना उद्देश्य 3टी पार्ट रही। गोटे हूँ ज्ञानात्मक पक्ष अर्थात विषयगत ज्ञान केते होची ताहा होची आमर फास्ट टार्गेट। द्वितीय विषय रही भावात्मक पक्ष आम जो विषय पढ़ाऊँ से संपर्क में पिलाटी कौन चिंतन करुच्ची सी हूँ भावात्मक पक्ष एवं प्रभावी होता है ताहा द्वारा शिक्षण जदि से भली पिला मान जदि करि थांती ताले सेमानकर शिक्षण प्रभावयुक्त होता है। शेष रही मनोगत्यात्मक पक्ष मनोगत्या प्रेरणायुक्त पक्ष एपरि 3 भाग में भाग होती संस्कृत शिक्षण उद्देश्य। सामान्य रूपेण संस्कृत शिक्षण से ज्ञानात्मक उद्देश्य किम अस्ति एकवारं पश्यामः। पंचतंत्र हितोपदेशं प्रति आग्रह सृष्टि। ज्ञानात्मक इत्युक्ते अस्माकं ज्ञान भंडार कुत्र अस्ति संस्कृत साहित्ये अस्ति। अतः संस्कृत साहित्यं प्रति रुचि उत्पादनात् पूर्वं पंचतंत्र हितोपदेश एताः कथाः भवन्ति अस्माकं बालकथाः। अतः तस्मिन् क्षेत्रे अस्माकं छात्राणां किञ्चित् आग्रह सृष्टि करणीया अस्ति एव। पुनश्च चाणक्य नीतिश्लोकः विदुर नीतिश्लोकान् उक्त्वा सामाजिक मूल्यबोधं जागृतं करणीयम्। नीतिश्लोकान् उक्त्वा अपि तान् किञ्चित् सामाजिकदृष्ट्या अपि किञ्चित् ते सक्रियः भवन्तु तदर्थमपि अस्माकं प्रयासः करणीयः एव। कालिदासादिकवीनां काव्यनाटकानां सम्पर्के सामान्यज्ञानं प्रदानं। कालिदासस्य यानि यानि नाटकानि सन्ति भासस्य यानि नाटकानि सन्ति तेषां विषये सामान्यरूपेण वयं परिचयं कारयित्वा सामान्य ज्ञानम अपि दातव्यम्। एतद् अस्माकं किं भवति संस्कृतशिक्षणस्य ज्ञानात्मक उद्देश्यं। प्रश्नटी को भल भाव बुझा दरकार परीक्षार रही पारे संस्कृत शिक्षण से किं ज्ञानात्मक उद्देश्यम एतेषु नास्ति इति। यदि भवन्तः विकल्पान् स्मरणे स्थापयन्ति यदि विकल्प गुड़िक स्मरण माने मन रखी दियन्ति ताहले किछि मध्ये असुविधा हुएनि। आमर 3टी लक्ष्य रही ज्ञानात्मक उद्देश्य। गोटे हूँ पंचतंत्र हितोपदेश प्रति तांकर आग्रह सृष्टि करवा। चाणक्य नीति श्लोक विदुर नीति श्लोक भर्तृहरि श्लोक यही सब सुभाषित व नीति श्लोक टे आम प्रेरणा प्रदान करवा से जेपरी सब को मन रखिए निज जीवन में व्यवहार करेंगे। पुणी थे कालिदास भली कवि मानकर काव्य नाटक इत्यादि विषय सामान्य ज्ञान प्रदान करवा। यही 3टी हूँ आमर संस्कृत शिक्षणर ज्ञानात्मक उद्देश्य। इदानीं भावात्मक लक्ष्यं किम् अस्ति अस्माकं संस्कृत शिक्षणे भावात्मक लक्ष्यं किं किम् अस्ति। छात्राणां संस्कृत भाषया सर्वांगीण विकासाय प्रेरणा प्रदानम। छात्राणां संस्कृत भाषया अर्थात सर्वांगीण विकास इत्युक्ते भाषा विकास इत्युक्ते स श्रवणे समर्थ भवतु भाषणे अपि समर्थ भवतु लेखने पठने अपि स यथा संस्कृत भाषया समर्थ भवतु तदस्माकम् अन्यमेक अपरमेकं लक्ष्यं भवति। साहित्य अनुराग उत्पादनम् इत्युक्ते अस्माकं संस्कृत साहित्ये यत् किमपि अस्ति तस्मिन् क्षेत्रे अपि तेषां यथा अनुराग आगमिष्यति इच्छाम् आगमिष्यति तदर्थमपि अस्माकं प्रयासः करणीयः एव। रामायण महाभारत आदि पाठयित्वा देशप्रेम भावना जागृत करणीया। रामायणं पठतु अथवा महाभारतं पठतु तत्र एकः विषयः निर्दिष्टः अस्ति सः विषयः भवति देशप्रेम भावना। भरतस्य यथा भातृप्रेम आसीत् रामस्य अपि तथैव पितृसत्यरक्षणम् एव तस्य लक्ष्यम् आसीत्। तथैव महाभारते अपि देशप्रेम भावना अस्ति। अतः रामायण महाभारत आदि विषयान् पाठयित्वा तान् सूचयामः यत् देशप्रेम भावना विषये अपि जागृतं वयं कारयामः। नीतिवाणी पुस्तकानां पठनाय उत्साहं प्रदानं। नीतिवाणी पुस्तकानि अपि ते यथा पठितुम् इच्छुकाः भविष्यन्ति तदर्थमपि वयं प्रयासं कुर्मः। भावात्मक इत्युक्ते तेषां भावनामध्ये यथा परिवर्तनं भविष्यति तदेव अस्माकं लक्ष्यम् अस्ति। काव्यनाटकादि पठित्वा रसानुभूति प्राप्तिः। काव्ये यत् अस्ति नाटकानि इत्यादि पठित्वा तस्य रस अनुभूति तत्र सब अलङ्काराणां महत्त्वम् इत्यादि विषये अपि सामान्यरूपेण तस्य यथा ज्ञानं भविष्यति तदपि अस्माकम् एकं लक्ष्यम् अस्ति। अलङ्कारस्य ज्ञानं नास्ति तस्य रसं यथा ते अनुभवं करिष्यन्ति। सर्जनात्मकशक्तेः अभिवृद्धेः साकं शास्त्रानुरागी यथा भविष्यन्ति। सर्जनात्मक इत्युक्ते रचनाकौशलस्य अभिवृद्धेः साकं ते यथा रचनां करिष्यन्ति तस्मिन् क्षेत्रे अपि अस्माकं प्रयासः भवेत्। पुनश्च ते यथा शास्त्र अनुरागी भविष्यति तदर्थमपि अस्माकं प्रयासः करणीयः एव। भावात्मकलक्ष्यं किं किम् अस्ति इत्युक्ते छात्राणां संस्कृतभाषया सर्वांगीण विकासाय प्रेरणा प्रदानं। छात्रमानଙ୍କର संस्कृत भाषार सर्वांगीण विकास। भाषा विकास इत्युक्ते कहवा अर्थ होउची श्रवण भाषण पठन लेखन यही सब कौशल विकास होउची प्रथम लक्ष्य। परवर्ती बिंदु रही
साहित्य अनुराग उत्पादन अर्थात संस्कृत साहित्य क्षेत्र से रुचि आसो से प्रयास होगा दरकार। रामायण महाभारत इत्यादि कथा कही से देश प्रेम भावना को जागृत करवा तार एक लक्ष्य। नीतिवाणी पुस्तक गुड़ी को पढ़ा निमंते आम उत्साह प्रदान करवा तार एक लक्ष्य होगा दरकार। काव्य नाटक आदि पढ़ी तार रस अनुभूति प्राप्ति होची आमर अन्य एक लक्ष्य। से भली सर्जनात्मक शक्तिर अभिवृद्धि सहित शास्त्र अनुरागी करवा आमर अन्य एक लक्ष्य रही। तो कहीपर सामान्य रूप से सब हूँ आमर भावात्मक लक्ष्य रही संस्कृत शिक्षण रही। कौशलात्मक लक्ष्य बा क्रियात्मक लक्ष्य कौन रही मनोगत्यात्मक लक्ष्य आम कहीपर स्पष्ट उच्चारणेन सह स्वमनोभाव प्रकाशनाय दक्षता प्रदानम। यथा सह स्पष्ट रूपेण उच्चारण करिसेंति कौशल कौशल चतुष्टयं भवति श्रवण कौशलम भाषण कौशलम पठन कौशलम लेखन कौशलम। अतः स्पष्ट उच्चारणेन सह स्वमनोभावना प्रकाशनाय स्पष्ट उच्चारण सहित स्वमनोभावना प्रकाशनार्थम दक्षतायाः अपि आवश्यकता अत्र भवति। परवर्ती बिंदु अस्ति स्वरचित विषयं लेखनेन सह विषय हृदयंगमं करणं। यत् सः रचनां करोति तद् लेखनेन सह विषय हृदयंगम करणं। विषयस्य अपि यत् सः लिखति यदि सः रामायण विषये किं विचिन्त्य लिखति तद् विषयं यथा सः हृदयंगम करिष्यति तदर्थमपि अस्माकं प्रयासः करणीयः। पठित विषयम् आधृत्य सभाकार्येषु सक्रियता प्रदानम्। अर्थात स यत्किमपि पठितवान् सभाकार्य इत्युक्ते भाषणस्पर्धा भवतु गीतस्पर्धा भवतु वाग्वर्धिनी भवतु संगोष्ठी भवतु एतेषु स्थानेषु अपि सः स्वस्य दक्षतां यथा प्रदर्शनं करिष्यन्ति तदर्थम् अपि अस्माकं प्रयासः करणीयः एव। कौशलात्मक लक्ष्य तीनोटी आमर रही कौन कौन ना स्पष्ट उच्चारण सहित निज मनोभाव को से जेपरी अन्य मान निकट में प्रकाश करि से हूँ आमर प्रथम लक्ष्य। द्वितीय लक्ष्य रोची निज विचार स्वरचित विषय अर्थात निजे रचना करिथिबा विषय को लेखिबा सहित ताको हृदयंगम जेपरी करि परिबा ताहा मध्ये एक लक्ष्य रही। परवर्ती विषय रही पठित विषय आदृत्य जहाँ से पढ़ी ताको मध्य आधार करिकी सभा कार्य जेपरी सक्रियतार सहित भाग ग्रहण करिपारिबो। जेपरिक सभा कार्य अर्थ होची से कौन सी सभा संचालन हो किंबा आशु भाषण प्रतियोगिता हो भाषण प्रतियोगिता हो संगोष्ठी रे भाषण प्रतियोगिता हो बा वाग्वर्धिनी से भाषण प्रदान करू बा किछि मध्य सभा कार्य से सक्रिय रूप से गीत प्रतियोगिता रे भाग ग्रहण करू एपरि सक्रियता रूप से किछि काम करि पारुछि ताहाले ताहार भाषा कौशल मध्य विकास है बोली आम कहीपर। तीनोटी लक्ष्य थिला गोटे हूँ ज्ञानात्मक अर्थात जो से ज्ञान गुड़ी को ग्रहण कर। द्वितीय थिला भावात्मक जो से विषय गुड़ी को बुझीब एवं हृदयंगम कर। तृतीय हूँ कौशलात्मक से जो सब कौशल चारोटी रही से क्षेत्र से दक्षता प्राप्ति सहित से गुड़ी को निज जीवन में किपर प्रयोग कर रही मुख्य लक्ष्य। शिक्षण उद्देश्य संपर्क यदि चर्चा कुर्मः चेत अत्र ब्लूम महोदय ब्लूम इत्युक्ते बेंजामिन ब्लूम महोदय से एतत्त्रयम् एव अस्माकं पक्षाः भवन्ति यथा ज्ञानात्मक पक्ष भावात्मक पक्ष मनोगत्यात्मक पक्ष अथवा कौशलात्मक पक्ष। ब्लूम महोदय से कदाचित् प्रश्नः भवति कदाचित् केषुचित् स्थानेषु बेंजामिन ब्लूम इति अपि तत्र उल्लिखितः भवति। अतः वक्तुं पारयामः यत् ज्ञानात्मक भावात्मक मनोगत्यात्मक एवं प्रकारेण ब्लूम महोदयस्य लक्ष्यत्रयं भवति वा पक्षत्रयम्। पश्यामः ज्ञानात्मक पक्ष इत्युक्ते किं ब्लूम महोदय स्वपुस्तके ज्ञानात्मक शैक्षिक उद्देश्यानां वर्गीकरणे बेंजामिन ब्लूम महोदय निमित्तं पक्ष षड्वर्गान्ते निर्धारणं ज्ञानं बोधः प्रयोगः विश्लेषणं संश्लेषणं मूल्यांकनम् एवं प्रकारेण ज्ञानात्मक पक्षं षड्वर्गेषु एव विभजितः अस्ति एव। एकवारं ग्राफ द्वारा वयम् एतत् पश्यन्तु। प्रारंभिक समय किम् अस्ति ज्ञानात्मक पक्षस्य प्रारंभिक नाम अंशः भवति ज्ञानम् अर्थात प्रारंभिक समय ज्ञानस्य आवश्यकता भवति। तदनन्तरं बोधः बोध इत्युक्ते अवबोधः। तृतीय अस्ति प्रयोगः चतुर्थे विश्लेषणं पंचमे संश्लेषणम् अन्ते मूल्यांकनम्। एकम् उदाहरणम् अत्र वयं भवतां पुरस्तात् एव उपस्थापयामि। अहं मम स्वस्य एकम् उदाहरणमेव स्थापयामि। एकवारं कक्षायाम् अहं किं कृतवान् उपरि इति शब्दम् अहं कक्षायाम् उपस्थापितवान् छात्राणां पुरतः उपरि इति शब्दमेव तेषां कृते उक्तवान् एव। अनन्तरम् उपरि इति शब्दं प्रयुज्य तेषां कृते एकं वाक्यम् अहम् उक्तवान् वृक्षस्य उपरि वानरः अस्ति। इदानीं तेषां ज्ञानम् अभवत् उपरि इत्युक्ते उपरि भागः इति भवति। इदानीं तेषां ज्ञानम् अभवत् उपरि इत्युक्ते उपरि भागः इति। इदानीं ते
बोध इत्युक्ते तेषाम् अवबोधः अपि अभवत्। उपरि भागं ते उपरि इति शब्दस्य अर्थं भवति उपरि भागे इति। प्रयोगम् इदानीम् उक्तवान् तेषां कृते भवन्तः एकमेकं वाक्यं वदन्तु। इदानीं ते उपरि इति शब्दस्य प्रयोगं कृत्वा एकमेकं वाक्यम् उक्तवन्तः। पुस्तकस्य उपरि मार्जनी अस्ति। भिन्नं भिन्नम् उदाहरणमेव ते स्वयम् उक्तवन्तः। एतत्तु स्व अनुभवमेव वदामि अहं। स्वयं प्रकोष्ठे अर्थात् कक्षाप्रकोष्ठे प्रयोगं कृतवान् एतत्। प्रारम्भिकसमये उपरि इति शब्दं तेषां कृते उक्तवान्। उपरि इति शब्दस्य अर्थं भवति संस्कृतभाषायाम् उपरि भागे। अनन्तरम् एकं वाक्यम् उक्तवान्, वृक्षस्य उपरि वानरः अस्ति, चित्रमाध्यमेन अपि दर्शितवान्। इदानीं तेषाम् अवबोधः, यदा वाक्यं दर्शितवान् चित्रं तेषाम् अवबोधः अभवत्। परवर्तिकाले ते वाक्येषु प्रयोगं कृत्वा उक्तवन्तः, तदेव भवति प्रयोगः एव। अनन्तरं ते विश्लेषणं कृतवन्तः। नाम केचन तत्र आसन् ये षष्ठीविभक्तिं न प्रयुज्य एव उक्तवन्तः, पुस्तकम् उपरि इति उक्तवन्तः। अतः पुस्तक उपरि इति उक्तवन्तः। तेषां विश्लेषणं ते स्वयं कृतवन्तः। नाम उपरि शब्दस्य कथनात् पूर्वं षष्ठीविभक्तिः भवति। अतः पुस्तकस्य उपरि, वृक्षस्य उपरि, विद्यालयस्य उपरि, एवं विश्लेषणं ते स्वयं कृतवन्तः। तदुपरान्त अहं कथं वदामि, ते कथं वदन्ति, अर्थात् शिक्षकस्य वाक्येन साकं तेषां स्वस्य वाक्यमपि ते स्वयं संश्लेषणं कृतवन्तः। अन्ते अस्ति मूल्याङ्कनं। स्वयमपि स्वस्य वाक्यं ते मूल्याङ्कनं कृतवन्तः। अतः अनेन किं भवति, तेषाम् आजीवनस्मरणे भवति यत् उपरि इति शब्दस्य अर्थम् उपरि भागे। तदर्थं यदि वयं वाक्यं वदामः तर्हि षष्ठीविभक्तिः प्रयुक्ता भवति इति तेषां सम्पूर्णरूपेण स्मरणे अभवत् एव। सामान्य ओडिया भाषा वदामि एव। थरे कौन ना मु स्कूल रे पिला गोटे शब्द देथिलि उपरि। संस्कृत रे एक शब्द पढ़ाया समय आसथिला उपरि, कष्ट शब्द बोलिकी। तो उपरि शब्द को पढ़ाया समय मु कौन करथिली ना, सेमाने गोटे वाक्य देथिली। उपरि शब्दर अर्थ होची उपरि भागरे, एवं ताकू व्यवहार करी गोटे वाक्य मध्य कहिथिली। तो ज्ञानात्मक रे कौन आसीगला, उपरि शब्दर अर्थ जानिले, बोधरे सेमाने साक्षात से विषयटी को जानि पारले। एणु सेमानकर वाक्य कहया पर सेमाने जेतु विषयटी को जानले ताहा बोध रे अंतर्भुक्त होइगला। सेमाने निजे जेतेबेले वाक्य रे प्रयोग कले ताहा समय ताहा होइगला प्रयोग। परवर्ती समय आसला विश्लेषण। बहुत जन कौन करथिले ना, वाक्य गुडी को उपरि शब्द प्रयोग करुथिले, किंतु षष्ठी व्यक्ति प्रयोग करी करनथिले। जेपरिक वृक्षस्य उपरि वा विद्यालयस्य उपरि, विद्यालय उपरि, पुस्तकम उपरि, एपरि प्रयोग करुथिले। तेबेले सेठी कौन होइछि ना, सेमानको विश्लेषण करिछि जे नाही उपरि शब्द प्रयोग पूर्वरु कौन हेबा दरकार ना, षष्ठी व्यक्ति प्रयोग हेबा दरकार। परवर्ती विषय रे सेमाने निज निज भितर संश्लेषण कले। अर्थात प्रथम पिलाटी किपरि कहूछि, द्वितीय पिलाटी किपरि कहूछि, ताहार वाक्य शैली किपर रहिछि, काहा वाक्य शैली केते लोकंक निकट रे पहुँची पार, शिक्षक को वाक्यटी भल लागुछि, निज निज भितर सेमान ताकु संश्लेषण करिकि गोटे भल वाक्य कहया पे प्रयास कले। एवं शेष रे मूल्यांकन कले कहार केते दूर वाक्यटी भल रहउछि, केते दूर शुद्धता रहउछि। तो ये रहउछि ज्ञानात्मक पक्ष। एणु सेमाने विषयटी को पूरा पूरी जानि देले आजीवन सेमानकर स्मरण रहिगला। जेतेबेले मध्ये मु सेमानकु पचारि उपरि शब्द को व्यवहार करी वाक्य को, तो सेमान आराम से कहि परिबे। तो एतदेव भवति अस्माकं ज्ञानात्मक पक्ष एव। परवर्ती काले बिंदु अस्ति भावात्मक पक्षः। भावात्मक पक्षं पश्यामः चेत् भावात्मक पक्षे तत्रापि अस्माकं लक्ष्यं त्रयं भवति। अभिवृत्ति, मूल्य, रुचि वा प्रशंसा संबंधे उद्देश्यानि निर्धारितानि सन्ति। शिक्षकस्य कर्तव्यम् इदं यत् सः भावात्मक उद्देश्यानां छात्राणां भावात्मक पक्षस्य रुचीनां संवेगानां मनोवृत्तीनां स्थायी भावानां च अधिकाधिक विकासं कुर्यात्। तो भावात्मक पक्षर अर्थ हेउची जे पिलामानंकर चिंतन शैलीर परिवर्तन। धरि नियंतु मु दिने कौन करछि, गोटे क्लास को पिलांकर जाइछि। वर्तमान रे घटना रही संस्कृत क्लास छुट्टीर ठीक पूर्व दिन। तो सही समय पिलांको मु कहिछि पिला माने खेलिबा। तो पिला माने बहुत इच्छुक होई जाइछन्ति खेलिबा बोलिकी, किंतु कहिछि संस्कृत रे खेलिबा और क्लास रे खेलिबा। पिलांकर इच्छा पूरापूरी कमी जाइछि। तो एही समय रे किपरि पिलांक प्रति मन भितर गोटे भल भावना आसीबो खेलिबा पई, क्लास भितर संस्कृत खेल, तो सी ताहाको मु जेतेबेले चिंता करूछि से विषयटी कौन कहब ना भावात्मक पक्ष। पिलांकर मन भितर जो परिवर्तन कराहब ताको भावात्मक पक्ष बोली कहा जाउछि। तो कौन एठी रहिछि, ब्लूम महोदय से मतानुसार भावात्मक पक्ष निमित्तमपि षड्वर्गाः सन्ति। ग्रहणम्, अनुक्रिया, सन्तोषः, अनुमूलनं, चिन्तनं, व्यवस्था। एकवारं विस्तृतरूपेण एतत् पश्यामः। ग्रहणम् इत्युक्ते विषयग्रहणं भवति। अनुक्रियानन्तरं प्रतिक्रिया। इदानीं पश्यन्तु, भवन्तः कक्षां प्रति गच्छन् तत्र गत्वा साक्षात् वदन्ति अद्य वयं संस्कृत व्याकरणं पठामः।
इदानीं केचन भवन्ति व्याकरणं पठितुं कदापि न इच्छन्ति। बालक बालकौ बालकः एवं एते शब्दाः सन्ति, रामः रामौ रामः शब्दः रटनं करणीयम् अस्ति, अतः पठितुं ते न इच्छन्ति, दर्शयन्ति पठनाय रुचिमेव ते न दर्शयन्ति। अतः तस्मिन् स्थाने शिक्षकस्य दायित्वं भवति व्याकरणस्य महत्त्वं बोधयित्वा व्याकरणं प्रति तेषाम् उत्साहवर्धनं, येन ते किं भविष्यन्ति, सन्तोषः भविष्यन्ति। अनन्तरम् अनुमूलनं ते करिष्यन्ति, मूल्याङ्कनं करिष्यन्ति, चिन्तनमपि तस्मिन् विषये करिष्यन्ति, पुनश्च आवश्यकता अनुगुणं व्यवस्थामपि करिष्यन्ति। एकं मातृभाषा उदाहरणम् एकमात्र उपस्थाप्य एव अग्रे गच्छामः एव। आरंभरे जेपरि कही पिलांकु क्लास रे जाई कही पिलाମାନେ आज खेलिबा, पिलाମାନେ बहुत उत्साह हो गले, किंतु जेतेबेले कहली क्लास रे खेलिबा, संस्कृत खेल खेलिबा, पिलाମାନେ कोन करिथिले ना विषयटी को तो ग्रहण करिथिले। जेतेबेले खेलिबा कहली से समय विषय ग्रहण होई गला, किंतु से प्रतिक्रिया कोन देखैथिले ना संस्कृत खेल कहला से निज सठिक रूप रे भल प्रतिक्रिया देखै नथिले। कहीं खेल तो ठीक अच्छे कि संस्कृत रे खेलिबा तो पिला भल लगी नाला, तो से प्रतिक्रिया से देखते। तो जितेबाला संस्कृत खेल किसी नियम को मुझे देखी तो से समय से कौन कले ना संतोष प्रकाश करते। खेल ना था दर्पण खेल, गोटे पिला अन्य एक पिला आगू जीव दर्पण सामने जपरी कार्य करते से करने कह, तो ये रही संतोष। पिला खेल नियम गुड़ी जिते जानिले से समय से कौन होती ना बहुत परिमाण खुशी हो जाती। परवर्ती समय रही अनुमूलनम। अनुमूलनम अर्थात प्रयोग करार थिला, किपरि ताको सठिक रूप से प्रयोग करा जीवो से विषय बुझेई। खेलर नियम गुड़िक से देखी, चिंतन कले केते दूर खेलटी ठीक रोचे, केते दूर भल लगुच, यही सब विषय से चिंतन करिसंती एवं शेष में से निमंते से खेलिया व्यवस्था करथिले एवं संपूर्ण क्लास संस्कृत क्लास रे संस्कृत खेल ही खेली थे। ये हूँ पिलांकर माइंड सेटअप को चेंज करने को कौन कहुना भावात्मक पक्ष। तो एतत् एव आसीत् भावात्मक पक्षस्य षड्पक्षः, येषां विषये वयं चर्चां कृतवन्तः। अग्रे पश्यामः मनोगत्यात्मक पक्षः। मनोगत्यात्मक पक्षं यदि वयं पश्यामः चेत् गामक क्रियासु शारीरिक क्रियासु यः अधिकं बलं ददाति तदेव भवति मनोगत्यात्मक पक्षः। अतः तदर्थं षड्वर्गाः सन्ति, यथा उद्दीपनं, कार्यकरणं, नियन्त्रणं, समायोजनं, वर्गीकरणं, पुनश्च स्वभावीकरणं, क्षम्यतां स्वभावीकरणम्, अन्ते अस्ति स्वभावः। एवं प्रकारेण तत्र षड्पक्षाः सन्ति। अत्रापि उल्लिखितः अस्ति स्पिन्सन् पुनश्च क्लिम्बर्श्वाप् एते महोदयौ अपि मनोगत्यात्मकपक्षसन्दर्भे स्वस्य मतम् अपि उपस्थापितवन्तः। तत्र ते पञ्चभागेषु विभक्तं कृतवन्तः, यथा प्रत्यक्षीकरणं, व्यवस्था, निर्देशात्मक अनुक्रिया, कार्यप्रणाली, जटिल प्रत्यक्ष अनुक्रिया। इदानीं स्पिन्सन् पुनश्च क्लिम्बर् महोदयस्य यत् पञ्चभागाः सन्ति तेषां विषये सामान्यरूपेण दृष्ट्वा एव अग्रे प्रश्नोत्तराणाम् अभ्यासमपि कुर्मः। मनोगत्यात्मकपक्षे कति पक्षाः सन्ति इत्युक्ते पञ्चपक्षाः सन्ति। प्रारम्भिकसमये अस्ति प्रत्यक्षीकरणं। प्रत्यक्षीकरणम् इत्युक्ते विषयम् उक्तवन्तः, इदानीं तस्य प्रत्यक्षीकरणं, यथा भवन्तः धेनुविषये पाठयन्ति, इदानीं साक्षात् धेनुमेव एकस्य चित्रं प्रदर्शयन्ति, अथवा भवन्तः विद्यालयविषये पाठयन्ति, इदानीं विद्यालयस्य चित्रमेकं स्थापयन्ति। तदर्थम् अस्माकं किं करणीयं, व्यवस्था अपि करणीया अस्ति। अथवा छात्रान् भवन्तः किं पाठयितुम् इच्छन्ति, एकवारं भवन्तः पुस्तकालयविषये पाठयितुम् इच्छन्ति, अतः इदानीं भवन्तः किं कुर्वन्ति, प्रत्यक्षीकरणं पुस्तकालयस्य विषयम् उपस्थापयन्ति। इदानीं पुस्तकालयं प्रति तान् भवन्तः किं कुर्वन्ति, साक्षात् नयन्ति एव। प्रत्यक्षीकरणम् अभवत् एव छात्राणां। पुस्तकालय इत्युक्ते किम्, इदानीं ते ज्ञातवन्तः। तत्र भवन्तः व्यवस्थां कुर्वन्ति, ते कथं तत् पुस्तकानि पठिष्यन्ति, तेषां मानसिकस्तरे कथं परिवर्तनम् इत्युक्ते पुस्तकानाम् अध्ययनं कथं ते करिष्यन्ति। पूर्वं ते पुस्तकालयं प्रति कदापि न आगतवन्तः, इदानीं पुस्तकालयं प्रति आगतवन्तः, तत्र आवश्यकता व्यवस्थामपि कुर्वन्ति। निर्देशात्मक अनुक्रिया, निर्देशानुसारं ते क्रियामपि प्रदर्शयन्ति, कार्याणि अपि अग्रे करन्ति। सर्व अन्ते एव जटिलप्रत्यक्ष अनुक्रियां यत्र अधिकः संशयः भवति तेषां समाधानस्य, तेषां समस्यानाम् अपि समाधानमपि ते कर्तुमपि प्रयासरताः भवन्ति। एतदेव भवति मनोगत्यात्मकपक्षस्य पञ्चपक्षः एव। इदानीम् एकवारं प्रश्नोत्तराणाम् एव अभ्यासं सामान्यरूपेण कुर्मः। डेस् विना भाषाशिक्षायाः उद्देश्यं पूर्णं न भवति। लक्ष्यं संस्कृतं ज्ञानं महत्त्वं। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। लक्ष्यं विना एव किं भवति, सम्यक् उत्तरम् अत्र लक्ष्यं विना भाषाशिक्षा उद्देश्यं पूर्णं न भवति।
संस्कृतशिक्षणस्य उद्देश्यानां निर्धारणसमये त्रयप्रख्याः सन्ति। अधस्तनेषु कः न उपयुक्तः पक्षः? समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। मनोवैज्ञानिकपक्षः, ज्ञानात्मकपक्षः, भावात्मकपक्षः, मनोगत्यात्मकपक्षः। ब्लूम् महोदयस्य एते त्रयपक्षाः एव निर्धारिताः सन्ति। अत्र मनोवैज्ञानिकपक्षस्य एव प्रभावः एव नास्ति एव, बिन्दुः एव तत्र नास्ति। अतः सम्यक् उत्तरम् अत्र मनोवैज्ञानिकपक्षः एव भवति। परवर्ती प्रश्नं पश्यन्तु। शिक्षणस्य कति उद्देश्यानि भवन्ति? शिक्षणस्य कति उद्देश्यानि भवन्ति? 3, 4, 5, 6। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। शिक्षणस्य कति उद्देश्यानि भवन्ति इति प्रश्नः अस्ति। शिक्षणस्य अस्माकम् उद्देश्यत्रयं भवति। अत्र शिक्षणस्य उद्देश्यत्रयं किं किम् एकवारमपि अहं स्पष्टतां करोमि। प्रारम्भिकसमये अस्ति व्यवहारकौशलप्राप्ति, पुनश्च प्रभाव उत्पादकता, पुनश्च चरित्रनिर्माणम्। एतत् त्रयमेव भवति अस्माकं शिक्षणस्य मुख्य उद्देश्यत्रयमेव। ब्लूम् महोदयानुसारं ज्ञानात्मकपक्षे कति सोपानानि सन्ति? उद्देश्य अत्र समीचीनम् उत्तरं सोपानत्रयम् इति भवति। तत्र प्रारम्भिकसमये आगच्छति प्रथमसोपाने ज्ञानात्मक, भावात्मक, मनोगत्यात्मक। क्षम्यताम्, अत्र ज्ञानात्मकपक्षे इति अस्ति। अहं तु केवलम् उद्देश्यानां सम्पर्के उक्तवान्। 6 पक्षाः सन्ति। क्षम्यताम्, अत्र ब्लूम् महोदयस्य मतानुसारं ज्ञानात्मकपक्षे 6 सोपानानि सन्ति। अहं तु केवलं तत्र सोपानानां विषये एव उक्तवान् एव। अत्र 6 सोपानेषु के सन्ति? ज्ञानं, बोधः, प्रयोगः, विश्लेषणं, संश्लेषणं, पुनश्च मूल्याङ्कनम्। एवं प्रकारेण अत्र 6 पक्षाः सन्ति ब्लूम् महोदयस्य मतानुसारं ज्ञानात्मकपक्षे। परवर्ती प्रश्नः अस्ति। प्रियङ्का लघुशिशूनां कृते सिंहशशकथां पाठयति। अनेन शिशूनां कस्मिन् क्षेत्रे विकासं भविष्यति इति तस्य किम् उद्देश्यमस्ति? सिंहशशकथा पाठनस्य, प्रियङ्कायाः सिंहशशकथा पाठनस्य किं लक्ष्यमस्ति? छात्राणां तत्र कस्मिन् क्षेत्रे छात्राणां विकासः भविष्यति इति प्रश्नः अत्र अस्ति। ये समीचीनम् उत्तरं जानते वक्तुम् अर्हन्ति एव। अवश्यम् एतस्य उत्तरं कमेण्ट् बाक्स् मध्ये भवन्तः लिखन्तु एव। तत्र समीचीनम् उत्तरं भवति ज्ञानात्मक उद्देश्यं। सिंहशशकथा पाठनस्य लक्ष्यमस्ति ते चरित्रनिर्माणं सम्यक् तेषां भवतु इति। अतः ज्ञानात्मकपक्षे अत्र समीचीनम् उत्तरं भवति। माधवः कक्षाप्रारम्भे रामायणस्य उदाहरणानि वदति। स कस्मिन् क्षेत्रे विकासाय प्रयत्नशीलः? ज्ञानात्मक, भावात्मक, कौशलात्मक। समीचीनम् उत्तरम् अत्र भवति ऑप्शन् द्वितीयः, भावात्मकलक्ष्यस्य एव लक्ष्यमस्ति। परवर्ती प्रश्नः अस्ति। अधस्तनेषु किं भावात्मककौशलस्य अंशः नास्ति? साहित्य अनुराग उत्पादनं, रामायणमहाभारतादि पाठयित्वा देशप्रेमभावना जागृता करणीया, नीतिवाणी पुस्तकानां पठनाय उत्साहप्रदानं, स्पष्ट उच्चारणेन सह स्वमनोभावप्रकाशनाय दक्षता प्रदानम्। अत्र समीचीनविकल्पः भवति तृतीयविकल्पः एव। तृतीयविकल्पे एव स्पष्ट उच्चारणेन सह स्वमनोभावप्रकाशनाय दक्षता कौशलात्मक अथवा मनोगत्यात्मकपक्षस्य एव लक्ष्यं भवति। संस्कृतसाहित्यस्य कश्चन अंशः मिता सर्वदा कक्षायां उच्चस्वरेण पठति, छात्रानपि पठनाय वदति। अनेन तस्य किम् उद्देश्यम् अस्ति? स्वयं पठति, छात्रानपि पठनाय आदेशं ददाति। अत्र तस्य किं लक्ष्यमस्ति? कौशलात्मक उद्देश्यं तस्य अस्ति। छात्राणां पठनकौशलस्य अथवा भाषणकौशलस्य कथं विकासः भविष्यति तदेव तस्य लक्ष्यम् अस्ति एव। परवर्ती प्रश्नः अस्ति एव। कदा ब्लूम् महोदय शैक्षिक उद्देश्यानां विषये स्वमतं दत्तवान्? 1956 तमवर्षे एव। परवर्ती प्रश्नः अस्ति। ज्ञानात्मकपक्षस्य सर्वोत्तमपक्षस्य नाम किम्? अन्ते अस्ति एव मूल्याङ्कनं। प्रारम्भिकसमये ज्ञानं, तदुपरान्त बोधः, प्रयोगः, विश्लेषणं, संश्लेषणम्, अन्ते अस्ति एव मूल्याङ्कनं। ज्ञानात्मकपक्षस्य सर्वोत्कृष्टतमपक्षः भवति मूल्याङ्कनमेव। मित्राणि, एतदेव अद्यतनसत्रम् आसीत् यत्र वयं चर्चां कृतवन्तः शिक्षण उद्देश्यानां सम्पर्के। आशा करोमि भवन्तः अपि सकुशलम् एतत् अध्ययनं कृतवन्तः। पुनः मिलामः आगामी सत्रे। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्।